श्री गुरुभ्यो नमः। श्रीमच्छङ्कर भगवतः कृतौ श्री मीनाक्षी पञ्चरत्नम्। श्रीः अथ श्री मीनाक्षी पञ्चरत्नम्। उद्यद्भानुसहस्रकोटिसदृशां केयूरकारोज्ज्वलां बिम्बोष्टीं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिं मुक्ताहारलसत्किरीटरुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नूपुरकिङ्किणिमणिधरां पद्मप्रभाबासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिं श्रीविद्यां शिववामभागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्राङ्कितबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिं श्रीमत्सुन्दरनायकीं भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधामम्बिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिं नानायोगिमुनीन्द्रहृन्निवसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रियुगलां नारायणेनार्चितां नादब्रह्ममयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीमीनाक्षी पञ्चरत्नं सम्पूर्णम्। श्रीगुरुभ्यो नमः। श्री मीनाक्षी द्वादश स्तोत्रम्। या देवी जगतां कर्त्री शङ्करस्यापि शङ्करी नमस्तस्यै सुमीनाक्ष्यै देव्यै मङ्गलमूर्तये सकृदाराध्ययां सर्वम् अभीष्टं लभते नरः नमस्तस्यै सुमीनाक्ष्यै देव्यै मङ्गलमूर्तये यस्याः प्रसादलेशेन भोरा मोक्षौ न दुर्लभौ नमस्तस्यै सुमीनाक्ष्यै देव्यै मङ्गलमूर्तये यया शिवोऽपि युक्तः सन् पञ्चकृत्यं करोति हि नमस्तस्यै सुमीनाक्ष्यै देव्यै मङ्गलमूर्तये यस्याः प्रीत्यर्थमनिशं लास्यं कुर्वन् शिवो बभौ नमस्तस्यै सुमीनाक्ष्यै देव्यै मङ्गलमूर्तये लक्ष्मी सरस्वती मुख्या यस्यास्तेजः कणोद्भवाः नमस्तस्यै सुमीनाक्ष्यै देव्यै मङ्गलमूर्तये या देवी मुक्तिकामानां ब्रह्मविद्याप्रदायिनी नमस्तस्यै सुमीनाक्ष्यै देव्यै मङ्गलमूर्तये यस्याः प्रणाममात्रेण वर्धन्ते सर्वसम्पदः नमस्तस्यै सुमीनाक्ष्यै देव्यै मङ्गलमूर्तये या स्तुता सर्वपापग्नि सर्वोपद्रवनाशिनी नमस्तस्यै सुमीनाक्ष्यै देव्यै मङ्गलमूर्तये या ध्याता परमाशक्तिः सर्वसिद्धिकरी शिवा नमस्तस्यै सुमीनाक्ष्यै
देव्यै मङ्गलमूर्तये यया देव्यापि विरहितः शिवोऽपि हि निरर्थकः नमस्तस्यै सुमीनाक्ष्यै देव्यै मङ्गलमूर्तये चराचरं जगत्सर्वं यस्याः पादसमुद्भवम् नमस्तस्यै सुमीनाक्ष्यै देव्यै मङ्गलमूर्तये इति श्रीमीनाक्षी द्वादशस्तोत्रं सम्पूर्णम्। श्री मीनाक्षी मणिमाला अष्टकम्। मधुरापुरीनायिके नमस्ते मधुरालापिशुकाभिरामहस्ते मलयध्वज पाण्ड्यराजकन्ये मयि मीनाक्षि कृपां विदेहि धन्ये कचनिर्जितकालमेघकान्ते कमलासेवितपादपङ्कजान्ते मधुरापुरवल्लभेष्टकान्ते मयि मीनाक्षि कृपां विदेहि शान्ते कुचयुग्मविदूतचक्रवाके कृपया पालित सर्वजीवलोके मलयध्वज सन्ततेः पताके मयि मीनाक्षि कृपां निदेहि पाके विधिवाहन जेतृकेलियाने विमतामोटनपूजिता पदानि मधुरेक्षणभावभूतमीने मयि मीनाक्षि कृपां विदेहि दीने तपनीयपयोजिनी तटस्थे तुहिनप्रायमहीधरोदरस्ते मदनारिपरिग्रहे कृतार्थे मयि मीनाक्षि कृपां विदेहि सार्थे कलकीरकलोक्तिनाददक्षे कलितानेकजगन्निवासि रक्षे मदनाशु गृहल्लकान्तपाणे मयि मीनाक्षि कृपां कुरु प्रवीणे मधुवैरिविरिञ्चि मुख्यसेव्ये मनसा भावितचन्द्रमौलिसव्ये तरसा परिपूरितयज्ञहव्ये मयि मीनाक्षि कृपां विदेहि भव्ये जगदम्ब कदम्बमूलवासे कमलामोदमुखेन्दु मन्दहासे मदमन्दिरहारिदृग्विलासे मयि मीनाक्षि कृपां विदेहि दासे पठतामणिशं प्रभातकाले मणिमालाष्टकमष्टभूतिदायी घटिता शतचातुरीं प्रदद्यात् करुणापूर्णकटाक्षसन्निवेशात् इति श्रीमीनाक्षी मणिमालाष्टकं सम्पूर्णं। श्रीगुरुभ्यो नमः।